नमस्ते, मम नाम कमला। अहं दिल्लीनगरे वसामि। बहु संवत्सराणि पूर्वमेव संस्कृतभाषा पठितवती। I can't talk properly, I'm just trying. कालिदासविरचितं कुमारसम्भवम् अपि पठितवान्, परन्तु तत्समये सम्भाषणं मुख्यत्वं नास्ति। अद्य प्रयत्नं करोमि। स्मरणं तत्पश्चात् विस्मरणमपि very difficult, कठिनमस्ति. My thanks to the teacher, to the guru and Vyoma. धन्यवादः बहुत बहुत.